शुभो भवेत् न च वचं नार्दलस्तोत्रं कीलकं न रहस्यकं न सूक्तं नाभिज्ञानं च न न्यासो न च वाचनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं सम्मनोच्चाटनादिकं पाठमात्रेण संसिद्ध्येत् कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं शं फट् स्वाहा इति मन्त्रः। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषादिनी नमस्ते शुम्भतन्त्रे च निशुम्भासुरघातिनी जागृतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐकारि सृष्टिरूपायै श्रीकारि प्रतिपालिका क्लींकारि कामरूपिण्यै बीजरूपे नमोऽस्तुते चामुण्डा चण्डकाली च ऐकारि वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी ह्रां ह्रीं ह्रूं धूर्जटे पत्नी वां ह्रीं ह्रूं वागधेश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुंकाररूपिण्यै झं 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 झंघनादिनी ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्यै ते नमो नमः हं तं चं तं तं पं यं शं ह्रीं हुं ऐं ह्रीं हं शं निजाग्रन् निजाग्रन् त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा पां ह्रीं ॐ पार्वती पूर्णा खां ह्रीं ॐ खेचरी तथा सां श्रीं सों सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्तिहेतरे अभक्तेनैव दातव्यं गोपीनं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् तस्य जायते सिद्धिर् अरण्ये रोदनं यथा इति श्रीदुर्गयामले गौरीतन्त्रे शिवपार्वती संवादे सिद्धकुञ्जिकास्तोत्र